इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी नवदिल्ल्यां चिली देशस्य राष्ट्रपतिना गैब्रियल बोरिक फॉन्ट इत्यनेन सह द्विपक्षीय संवादं समाचरितवान्। विविध क्षेत्रेषु अनेकेषु सन्धिपत्रेषु च हस्ताक्षरं कृतवान्। लोकसभा 24-2000 वक्फ संशोधन विधेयके विचारं करिष्यति अथ च श्वः इदं पारितं भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः भारतम् आंकिकीय देय प्रणाल्यां वैश्विकस्तरे स्थापयितुम् RBI इत्यस्य प्रयत्नानां प्रशंसाम् अकरोत्। केन्द्रीयः गृहमन्त्री अमितशाहः अकथयत् यत् प्रशासनं नक्सलमुक्त भारतस्य निर्माणदिशि बृहत् पदक्षेपम् उत्थापयति। वामपन्थ्युग्रवादेन सर्वाधिक प्रभावितानां जनपदानां संख्या 12तः अपचीय 6 यावत् जाता। भारतेन भूकंप प्रभाविताय म्यांमार देशाय मानवीय सहायता प्रवर्धिता। C-130J इत्येतत् विमानं समेत्य भारतीय नौसेनायाः 3 अपि जलपोताः साहाय्य सामग्रीभिः सह प्रस्थिताः। अपि च IPL 20-20 क्रिकेट क्रीडायां लखनऊ सुपर जायंट्स दलम् अद्य सायंकाले लखनऊ नगरे पंजाब किंग्स दलं सम्मुखीकरिष्यति। अथ वार्ताः विशदीकृत्य। अद्य भारत चिली देशौ आपत्प्रबन्धनाय सांस्कृतिक विनिमयाय च सहमतिं प्रकटितवन्तौ। उभयपक्षाभ्याम् अंटार्कटिका सहयोगमादाय आशयपत्रस्यापि परस्परम् आदानप्रदानं विहितम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्यां चिली देशस्य राष्ट्रपतिना गैब्रियल बोरिक फॉन्ट इत्यमुना सह संवादं साधितवान्, यत्र भारत चिली देशयोः सम्बन्धमाश्रित्य विविध पक्षेषु चर्चा समभवत्। श्रीमोदिना अतिथिगणमान्यस्य सम्मानार्थं मध्याह्न भोजनस्यापि आयोजनं विहितम्। वार्ताहरैः सह संवादक्रमे श्रीमोदिना प्रोक्तं यत् चिली देशः लैटिन अमेरिकायां भारतस्य महत्वपूर्णः सहयोगी देशः वर्तते। तेन प्रोक्तं यत् अद्यतन चर्चायाम् आगामिषु दशकेषु सहयोगवर्धनार्थं नूतनयोजनाः अन्वीक्षिताः। प्रधानमन्त्रिणा उक्तं यत् उभयपक्षाभ्यां स्वीयदलानि व्यापकार्थिक सहभागितायै चर्चार्थं निर्दिष्टानि सन्ति। तेन प्रोदीरितं यत् महत्वपूर्ण खनिजक्षेत्रे सहभागितायै विशेषबलं प्रदास्यते। श्रीमोदिना कथितं यत् भारतम् आंकिकीय सार्वजनिक अवसंरचना क्षेत्रे नवीकरणीयोर्जा रेलवे अंतरिक्षादिषु क्षेत्रेषु च चिली देशाय स्वानुभवान् प्रदातुं कटिबद्धमस्ति। प्रधानमन्त्रिणा कथितं यत् भारतदेशः चिली देशम् अंटार्कटिकायाः प्रवेशद्वारत्वेन पश्यति। 25-2000 वक्फ संशोधन विधेयकं श्वः लोकसभायां विचारार्थम् अनुमोदनार्थं च समायास्यति। संसदीय कार्यमन्त्री किरेन रिजिजू इत्येषः अद्य संसद्भवने वार्ताहरैः सह संवादक्रमे प्रोक्तवान् यत् सदने विधेयकोपरि 8 होरां यावत् चर्चा भविष्यतीति निर्णयो सञ्जातः। तेनोदीरितं यत् कार्यमन्त्रिणा समित्युपवेशने अयं निर्णयो जातः यत् सदनस्य भावनामवलोक्य चर्चायाः समयः संवर्धेत। तेन प्रोक्तं यत् प्रशासनं विधेयकसम्बद्धानां समेषामपि प्रश्नानाम् उत्तरप्रदानार्थं सन्नद्धमस्ति। अस्य विधेयकस्य विरोधे मन्त्रिणा आरोपितं यत् विपक्षिणः तुष्टीकरणस्य राजनीतिकारणात् अस्य विधेयकस्य विरोधे सन्ति। इतः प्राक् विभिन्नप्रकरणेषु विपक्षस्य विरोधकारणात् लोकसभा मध्याह्न 2 यावत् स्थगितासीत्। शून्यकालावधौ समाजवादी पार्टीति दलस्य नेतुः राणा सांगा इत्यस्योपरि कथितवक्तव्यानन्तरं समाजवादी पार्टीति दलस्य नेतारः रामजीलाल सुमनोपरि कथितप्रहारस्य प्रकरणोत्थापनार्थं प्रयासरताः आसन्। अपरत्र कांग्रेस TMC सांसदाः डुप्लिकेट इलेक्टोरल इति प्रमाणसङ्ख्यासम्बद्ध प्रकरणान्यादाय सदने कोलाहलरताः आसन्। अध्यक्षेण ओम बिरला इत्यमुना विपक्षी सदस्यैः विभिन्न प्रकरणेषु प्रदत्तस्य स्थगनपत्रस्य निराकरणं कृतं। सहैव तेन सबलं प्रोक्तं यत् सदनं नियमानुसारेण प्रचलिष्यति।
राष्ट्रपतिः द्रौपदी मुर्मुः प्रोक्तवती यत् भारतीय रिजर्व बैंकेन वित्तप्रदेय संरचनायाः आधुनिकीकरणं विधाय आंकिकीय देय प्रणाल्यां महत्वपूर्ण भूमिका समाविष्कृता। अद्य मुम्बय्यां भारतीय रिजर्व बैंकस्य 90-वर्षसम्पूर्ति समारोहे प्रवदन्त्या द्रौपदी मुर्मू इत्यनया प्रकाशितं यत् विगतेषु 9 दशकेषु केन्द्रीय वित्तालयस्य यात्रा प्रशासनस्य नीत्यनुरूपमेव सञ्जाता। तया सबलं प्रतिपादितं यत् यथा भारतदेशः स्वतन्त्रशताब्द्याभिमुखं गच्छति तथैव 47-अधिक-2000तमस्य विकसितभारताभियानं तादृशस्य वित्तीय पारिस्थितिकी तन्त्रस्य अपेक्षां करोति यः अभिनवम् अनुकूलं सर्वसुलभं च स्यात्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। केन्द्रीय गृहमन्त्री अमितशाहः अवदत् यत् प्रशासनं नक्सल मुक्त भारतस्य निर्माणदिशि बृहत् पदक्षेपम् उत्थापयति। सामाजिक सञ्चारपटले एकस्मिन् सन्देशे श्री शाहः अवदत् यत् वामपन्थ्युग्रवादेन सर्वाधिक प्रभावितानां जनपदानां संख्या 12तः न्यूनीकृत्य 6 यावत् कृत्वा राष्ट्रं नूतनं लक्ष्यम् अवाप्नोत् इति। गृहमन्त्रिणा बलं प्रदत्तं यत् प्रशासनं सर्वव्यापी विकासं सुनिश्चितं कुर्वन् नक्सलवादं प्रति दृढदृष्ट्या सह सशक्तं सुरक्षितं समृद्धं च भारतं निर्माति। गृहमन्त्री एतदपि उक्तवान् यत् भारतं 26-अधिक-2000तमवर्षस्य मार्च मासस्य 31 दिनाङ्कपर्यन्तं नक्सलवादं पूर्णतया उन्मूलयितुं प्रतिबद्धम् अस्ति इति। विदेशकार्यमन्त्री डॉक्टर एस जयशंकरः अवदत् यत् ऑपरेशन ब्रह्मा इत्यस्य अन्तर्गतं भारतीय वायुसेनया निर्मितं C-130J इत्येतत् विमानं 16 टन्मिता आवश्यक मानवीय सहायता, तण्डुलानि, आवश्यक खाद्यवस्तूनि च वहन् अद्य प्रातः दिल्लीतः माण्डले नगरं प्रति प्रस्थितम्। तेनोक्तं यत् भारतीय नौसेनायाः INS घरियाल इति पोतः 42-अधिक-400 मीट्रिक टन्मितैः आवश्यक खाद्यपदार्थैः सह विशाखापत्तनम नगरात् प्रस्थितः। डॉक्टर जयशंकरः अवदत् यत् माण्डले नगरे भारतीय सेनायाः क्षेत्र चिकित्सालय विभागः कार्यान्वितः अस्ति इति। एतदतिरिच्य म्यांमार देशे गत सप्ताहे 7.7 तीव्रतायुतेन भूकम्पेन मृतानां संख्या समभिवर्ध्य 9-अधिक-700 यावत् सञ्जाता। अथ च एकां वाहिनीं सम्बोधयन् सैन्यनेता मिनॉन्ग ह्लाइंग उक्तवान् यत् इयं संख्या 3000 भविष्यति इति सम्भाव्यते। न्यूनातिन्यूनम् 21-500 जनाः व्रणिताः तथा च 41-अधिक-400 जनाः अधुनापि लुप्ताः सन्ति। थाईलैंड देशे अनेन प्रचण्ड भूकम्पेन न्यूनातिन्यूनं 20 जनाः मृताः। भारतीय नौसेनायाः INS करमुख, INS घरियाल, LCUS-2 इत्येते त्रयः पोताः 500 टन्मिताधिकाभिः अतिरिक्त सहायक सामग्रीभिः सह यांगून नगरं प्रति गच्छन्तः सन्ति। IPL 20-20 क्रिकेट क्रीडायां लखनऊ सुपर जायंट्स इत्येतत् दलं लखनऊ नगरस्य एकाना क्रिकेट क्रीडाङ्गणे पंजाब किंग्स इत्येतत् दलं सम्मुखीकरिष्यति। इयं स्पर्धा सायं 7:30 प्रारप्स्यते। लखनऊ दलं तृतीये स्थाने अथ च पंजाब दलं पंचमे स्थाने स्तः। लखनऊ दलेन स्वीयान्तिम स्पर्धा सनराइजर्स हैदराबादं विरुध्य 5 स्तोभैः विजिता। पंजाब दलेन गुजरात टाइटन्स दलं 11 धावनाङ्कैः पराजितम्। इति वार्ताः।